पीताम्बरं करविराजितशङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अधिसुन्दरमन्तहासं वाधालये च मनिषं हृदि भावयामि. இரண்டாவது தசகம், பகவானுடைய திருமேனி வர்ணனை. சூரியஸ்பர்த்தி கிரீட்டம் ஊர்த்வதிலக प्रोद्भासि पालान्तरं कारुण्याकुल नेत्रम् आर्द्र हसितोल्लासं सुनासापुटं दण्डोद्यन् मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्स दीप्रं भजे. सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि पालान्तरम् प्रोद्भासि पालान्तरम् प्रोद्भासि पालान्तरम् सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् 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 कण्ठोज्ज्वलत्कौस्तुभम् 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 कण्ठोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल त्वद्रूपं वनमाल्यहारपटल त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीभ्रं भजे श्रीवत्सदीभ्रं भजे श्रीवत्सदीभ्रं भजे त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीभ्रं भजे. सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलक प्रोद्भासि बालान्तरम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीभ्रं भजे. केयूराङ्गतकङ्कणोत्तम महारत्नाङ्गुलीयाङ्गित श्रीमद्बाहु चतुष्कसङ्गत गताशङ्कारि पङ्गेरुहां काञ्चि काञ्चन काञ्चि लाञ्छित लसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम्. केयूराङ्गतकङ्कणोत्तम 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 महारत्नाङ्गुलीयाङ्कित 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 केयूराङ्गदकङ्कणोत्तम। महारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गत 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 गदासङ्कारि पङ्गेरुहा गतासङ्कारि पङ्गेरुहा गताशङ्कारि पङ्गेरुहा श्रीमद्बाहुचतुष्कसङ्गत गताशङ्कारि पङ्गेरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलस काञ्चित् काञ्चन काञ्चिलाञ्चितलस काञ्चित् काञ्चन काञ्चिलाञ्चितलस काञ्चित् काञ्चन काञ्चिलाञ्चितलस पीताम्बरालम्बिनी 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 काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदाम् आलम्बे विमलाम्बुजद्युतिपदाम् आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम् मूर्तिं तवार्तिच्छिदम् मूर्तिं तवार्तिच्छिदम् आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम् केयूराङ्गत कङ्कणोत्तम महारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गत गताशङ्कारि पङ्गेरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम्। यत्रैलोक्य महीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। यत्रैलोक्यमहीयसोऽपि महितम् यत्रैलोक्यमहीयतोऽपि महितम् यत्रैलोक्यमहीयसोऽपि महितम् सम्मोहनं मोहनात् सम्मोहनं मोहनात् सम्मोहनं मोहनात् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरम् कान्तं कान्तिनिधानतोऽपि मधुरम् कान्तं कान्तिनिधानतोऽपि मधुरम् माधुर्यधुर्यात् अपि माधुर्यधुर्यात् अपि माधुर्यधुर्यात् अपि कान्तं कान्तिनिधानतोऽपि मधुरम् माधुर्यधुर्यात् अपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् सौन्दर्योत्तरतोऽपि सुन्दरतरम् सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपम् आश्चर्यतोऽपि त्वद्रूपम् आश्चर्यतोऽपि त्वद्रूपम् आश्चर्यतोऽपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकम् आश्चर्यं भुवनेन कस्य कुतुकम्। आश्चर्यं भुवनेन कस्य कुतुकम्। पुष्णाति विष्णो विभो। पुष्णाति विष्णो विभो। पुष्णाति विष्णो विभो। आश्चर्यं भुवनेन कस्य कुतुकम्। पुष्णाति विष्णो विभो। यत्रैलोक्यमहीयसोऽपि महितम् सम्मोहनं मोहना कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यात् अपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकम्। पुष्णाति विष्णो विभो। तत्तादृक् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्य वद कष्टम् अच्युत विभो। त्वद्रूप मानोञ्जग प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवातोदभूत्। तत्तादृग्मधुरात्मकं तव वपुस्। तत्तादृग्मधुरात्मकं तव वपुस्। तत्तादृग्मधुरात्मकं तव वपुस् सम्प्राप्य सम्पन्मयी। सम्प्राप्य सम्पन्मयी। सम्प्राप्य सम्पन्मयी। तत्तादृग्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरम्। सा देवी परमोत्सुका चिरतरम्। सा देवी परमोत्सुका चिरतरम्। नास्ते स्वभक्तेष्वपि। नास्ते स्वभक्तेष्वपि। नास्ते स्वभक्तेष्वपि। सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबद कष्टम् अच्युत विभो। तेनास्याभत कष्टम् अच्युत विभो। तेनास्याभत कष्टम् अच्युत विभो। त्वद्रूपमानोऽञ्जक। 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 तेनास्याभत कष्टम् अच्युत विभो। त्वद्रूपमानोऽञ्जक प्रेमस्थैर्यमयात् अचापलबलात्। प्रेमस्थैर्यमयात् अचापलबलात्। प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवातोदभूत्। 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 प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवातोदभूत्। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबद कष्टम् अच्युत विभो। त्वद्रूपमानोऽञ्जक प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवातोदभूत्। लक्ष्मीस्थावकरामणीयकहृदैवेयं परेष्वस्तिरेति अस्मिन् अन्यदपि प्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधरा। लक्ष्मीस्तावकरामणीयककृतैवेयं परेष्वस्थिरेति। लक्ष्मीस्तावक रामणीयककृतैवेयं परेष्वस्थिरेति। लक्ष्मीस्तावक रामणीयककृतैवेयं परेष्वस्थिरेति। अस्मिन् अन्यत् अभिप्रमाणम् अधुना। अस्मिन् अन्यत् अभिप्रमाणम् अधुना। अस्मिन् अन्यत् अभिप्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते। वक्ष्यामि लक्ष्मीपते। वक्ष्यामि लक्ष्मीपते। अस्मिन् अन्यत् अपि प्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तन। ये त्वद्ध्यानगुणानुकीर्तन। ये त्वद्ध्यानगुणानुकीर्तन रसासक्ता हि भक्ता जनाः। रसासक्ता हि भक्ता जनाः। रसासक्ता हि भक्ता जनाः। ये त्वद्ध्यानगुणानुकीर्तन रसासक्ता हि भक्ता जनाः। तेष्वेषा वसति स्थिरैव दयित। तेष्वेषा वसति स्थिरैव दयित। तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधरा। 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 तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधरा। लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेति। अस्मिन् अन्यत् अपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तन रसासक्ता हि भक्ता जनाः। तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधरा। एवं भूत मनोज्ञता नवसुधा निष्यन्द सन्दोहनं त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गगं व्यासिञ्चत्यपि शीतपास्पविसरैर् आनन्द मूर्छोद्भवैः। एवं भूतमनोज्ञता नवसुधा। एवं भूतमनोज्ञता नवसुधा। एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनं। निष्यन्द सन्दोहनं। निष्यन्द सन्दोहनं। एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनं त्वद्रूपं परचित् रसायनमयं। त्वद्रूपं परचित् रसायनमयं। त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम्। चेतोहरं शृण्वताम्। चेतोहरं शृण्वताम्। त्वद्रूपं परचित् रसायनमयं चेतोहरं शृण्वताम्। सद्य प्रेरयते मतिं मदयते। सद्य प्रेरयते मतिं मदयते। सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम्। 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 सद्य प्रेरयते मतिं मथयते रोमाञ्चयत्यङ्गकम्। व्यासिञ्चत्यपि शीतबाष्पविसरैर् व्यासिञ्चत्यपि शीतबाष्पविसरैर् व्यासिञ्चत्यपि शीतबाष्पविसरैर् आनन्दमूर्च्छोद्भवैः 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 व्यासिञ्चत्यपि शीतबाष्पविसरैर् आनन्दमूर्च्छोद्भवैः। एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनम् त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम्। सद्य प्रेरयते मतिं मथयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत् अपि शीतबाष्पविसरैरानन्द मूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैक रसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्ते निःश्रमम् एव विश्वपुरुषैर्लभ्या रमावल्लभ। एवं भूततया हि भक्त्यभिहितो एवं भूततया हि भक्त्यभिहितो एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् योगस्य योगद्वयात् योगस्य योगद्वयात् एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो कर्मज्ञानमयात् पुरुषोत्तमतरो कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते योगीश्वरैर्गीयते योगीश्वरैर्गीयते। कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके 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 त्वयि खलु प्रेम प्रकर्षात्मिका त्वयि खलु प्रेम प्रकर्षात्मिका त्वयि खलु प्रेम प्रकर्षात्मिका सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रमं एव विश्वपुरुषैर् भक्तिर्निःश्रमं एव विश्वपुरुषैर् भक्तिं निःश्रमं एव विश्वपुरुषैर् लभ्या रमावल्लभ लभ्या रमावल्लभ लभ्या रमावल्लभ। भक्तिर्निःश्रमं एव विश्वपुरुषैर् लभ्या रमावल्लभ। एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रमं एव विश्वपुरुषैर् लभ्या रमावल्लभ। निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभितं तद्धूरेत्यफलं यदौपनिषद ज्ञानोपलभ्यं पुनः तत् व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वाधीयसी श्रेयसी। निष्कामं नियतस्वधर्मचरणं निष्कामं नियतस्वधर्मचरणं निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभितं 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 निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभितं तद्धूरेत्यफलं यदौपनिषद तद्धूरेत्यफलं यदौपनिषत् तद्धूरेत्यफलं यदौपनिषत् ज्ञानोपलभ्यं पुनः ज्ञानोपलभ्यं पुनः ज्ञानोपलभ्यं पुनः तद्धूरेत्यफलं यतौपनिषत् ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं तत्त्वव्यक्ततया सुदुर्गमतरं तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो चित्तस्य तस्माद्विभो चित्तस्य तस्माद्विभो तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं त्वत्प्रेमात्मकभक्तिरेव सततं त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसी श्रेयसी स्वाधीयसी श्रेयसी स्वाधीयसी श्रेयसी त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसी श्रेयसी। निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभितं तद्धूरेत्यफलं यदौपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसी श्रेयसी। अध्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपदे तवाप्युचितताम् आयान्ति किं तावता तिष्ट्वा तर्कपथे परं तव वपुर् ब्रह्माख्यम् अन्ये पुनः चित्तार्द्रत्वं ऋते विचिन्त्य बहुभिर् सिद्ध्यन्ति जन्मान्तरैः। अत्यायासकराणि कर्मपटलान् अत्यायासकराणि कर्मपटलान् अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला याचर्य निर्यन्मला யாச்சரிய நிர்மன்மலா. அந்த இடத்துல அத்தியாயாச கராணி கர்ம பட்டலானி ஆச்சரிய நிர்யன்மலா அப்படின்னு பிரிச்சு சில பேர் படிக்கிறது உண்டு. அத்தியாயாச கராணி கர்ம பட்டலானி ஆச்சரிய நிர்யன்மலா. யாருக்கு எது வசதியா இருக்கோ அப்படியே சேவிக்கலாம். அத்தியாயாச கராணி கர்ம பட்டலான் யாச்சரிய நிர்யன்மலா. भोते भक्तिपदे तवाप्युचितताम्, बोधे भक्तिपदे तवाप्युचितताम्, बोधे भक्तिपदे तवाप्युचितताम् आयान्ति किं तावता, आयान्ति किं तावता, आयान्ति किं तावता। बोधे भक्तिपदे तवाप्युचितताम् आयान्ति किं तावता। क्लिष्ट्वा तर्कपदे परं तव वपुर्, क्लिष्ट्वा तर्कपदे परं तव वपुर्, क्लिष्ट्वा तर्कपथे परं तव वपुर् ब्रह्माख्यम् अन्ये पुनः, ब्रह्माख्यम् अन्ये पुनः, ब्रह्माख्यम् अन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः, चित्तार्द्रत्वमृते विचिन्त्य बहुभिः, चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः, सिद्ध्यन्ति जन्मान्तरैः, सिद्ध्यन्ति जन्मान्तरैः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपदे तवाप्युचितताम् आयान्ति किं तावता। क्लिष्ट्वा तर्कपथे परं तव वपुर् ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी अग्लेशतस्तन्वती सद्य सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढि रसार्द्रता द्रुततरं वातालयाधीश्वर। त्वद्भक्तिस्तु कथारसामृतझरी, त्वद्भक्तिस्तु कथारसामृतझरी, त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं, निर्मज्जनेन स्वयं, निर्मज्जनेन स्वयं त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीं, सिद्ध्यन्ति विमलप्रबोधपदवीं, सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती, अक्लेशतस्तन्वती, अक्लेशतस्तन्वती सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्ययि विभो, सद्यः सिद्धिकरी जयत्ययि विभो, सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद, स्वैवास्तु मे त्वत्पद, सैवास्तु मे त्वत्पद प्रेम प्रौढिरसार्द्रता धृततरम्, प्रेम प्रौढिरसार्द्रता धृततरम्, प्रेम प्रौढिरसार्द्रता धृततरम् वातालयाधीश्वर, वातालयाधीश्वर, वातालयाधीश्वर प्रेम प्रौढिरसार्द्रता धृततरम् वातालयाधीश्वर। त्वद्भक्तिस्तु भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ती विमलप्रबोधपदवीम् अग्लेशतस्तन्वती। सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वद्वथ प्रेम प्रौढिरसार्द्रता धृततरं वाधालयातीश्वर। कृष्णा गुरुवायूरप्पा शरणं। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। श्री हरिये नमः।